मङ्गलाचरणम्। ॐ सहना भवतु, सहनावतु सह सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं। प्रथमं प्रकरणम् अस्माभिः समाप्तम्। अधुना द्वितीयं प्रकरणं प्रति गच्छामः। द्वितीयं प्रकरणं सन्धिप्रकरणं। सन्धिप्रकरणेषु अपि अस्माभिः स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि, अत्र तु पञ्चसन्धिप्रकारं वयं द्रक्ष्यामः। पञ्चसन्धिषु अन्ते एव वदिष्यामि पञ्चसन्धयः काः काः सन्धयः तत्र अस्माभिः पठिताः। यदा पञ्चसन्धिप्रकरणं समाप्तिं यास्यति तदा तद्विषये विस्तारेण वक्तुं शक्नोमि, यतोहि तत्र भवतामपि तत्र ज्ञानं किञ्चित् किञ्चित् भविष्यति इति कृत्वा। अधुना वदामश्चेत् किञ्चित् तत्र क्लिष्टता स्यात्। पञ्चसन्धेः प्रथमं प्रकरणम् अस्ति अच् सन्धि। अधुना अस्माभिः माहेश्वरसूत्राणि दृष्टानि। ऐ उन्, ऋल् ऋक्, ए ओङ्, ऐ औच्, हयवरट्, लन्, यमङ्गणनं, जभय, घडदश्, जवगडदश्, खपछटतचटतौ, कपै, शशसर्, हल् इति। तत्र सर्वप्रथमम् अच् इति प्रत्याहारः अस्माभिः अवगतः। अच् इति कथनेन केषां वर्णानां ग्रहणं भवति? अ, इ, उ, ऋ, लृ, ए, ऐ, ओ, औ नाम सर्वेषां स्वराणां ग्रहणम् अच् इति कथनेन भवति। अधुना सन्धिप्रकारः कः इति चेत् अच् सन्धि। अच् सन्धि इत्युक्ते स्वरसन्धिः। सो प्रथमतया वयं स्वरसन्धिं पश्यामः। अस्तु, स्वरसन्धौ अपि अधुना साक्षात् सूत्रार्थं प्रति सूत्रं प्रति गच्छामः। प्रत्ययाः, एतेषां सर्वेषां प्रत्ययानाम् अभ्यासः भवद्भिः कृतः एव स्यात्। यथा यथा आवश्यकता तेषां भविष्यति तथा तथा वयं तान् उपयुज्मः प्रत्याहारान्, किन्तु सरलमेव अस्ति इति कृत्वा अहम् अधुना न पृच्छामि। अस्तु, अथ अच् सन्धिः इति नाम। अथ नाम अधुना संज्ञाप्रकरणं समाप्तं, ततः अनन्तरं नूतनं प्रकरणम् अस्ति इति कृत्वा अच् सन्धि। नाउ अथ मीन्स नाउ आरंभार्थे अथ शब्दः प्रयुक्तः। अच् नाम स्वरः, सन्धिः, सन्धिः इत्युक्ते कनेक्षन्। सौण्ड् खलु न किम्? प्रश्नः अस्ति वा कोऽपि? न महोदय। नास्ति नास्ति। अस्तु, हाँ, प्रथमं सूत्रम् एकेन रिपीट् कर्तव्यम्, अनुवदनीयम्। इको यनचि। अधुना सूत्रात् प्राक् अहं किञ्चित् वक्तुम् इच्छामि। सर्वेपि प्रत्याहाराः हलन्ताः। अच् इति कथनेन तत्र हलन्तचकारः वर्तते। यद्यत् प्रत्याहारः भविष्यति तत्र तत्र हल् वर्णः अन्ते तु भवति एव। चेत् भवतां कार्यम् एवं यद् भवद्भिः भूभृत् इति शब्दः स्मर्तव्यः, तस्य सर्वाणि अपि रूपाणि स्मर्तव्यानि। हलन्ते ये ये शब्दाः भवन्ति तेषां रूपाणि निश्चयेन
मनसि स्यात्। तेषां रूपाणि मनसि भवेयुः। अस्तु, यदि भूभृत् शब्दं चालयामश्चेत् भूभृत् भूभृतौ भूभृतः, भूभृतं भूभृतौ भूभृतः भूभृता, तथैव इक् इति प्रत्याहारं चालयन्तु। इक् इकौ इकः, इकम् इकौ इकः, इका इग्भ्याम् इग्भिः, इके इग्भ्याम् इग्भ्यः। एवमेव इक् प्रत्याहारस्य, यण् प्रत्याहारस्य, अच् प्रत्याहारस्य रूपाणि भवन्ति चेत् अधुना अद्य कक्षायाः अनन्तरं भूभृत् इति शब्दस्य पाठान्तरणं भवद्भिः कर्तव्यं। तथैव सर्वेपि प्रत्याहाराः तेषां डिक्लेशन् भविष्यति। अस्तु, अधुना इक् यण् अच् इति प्रत्याहारत्रयम्। इक् प्रत्याहारे के वर्णाः आगच्छन्ति? इ उ रु लु ए ओ सॉरी इ उ रु लु। हाँ, इ उ ऋ लृ इति चत्वारः वर्णाः। यण् इत्यत्र य व र ल, समीचीनम्। अच् इत्यत्र सर्वेपि स्वराः। समीचीनम्। अधुना एते तु आसन् प्रत्याहाराः। एतेषां डिक्लेशन् विषये अस्माभिः भूभृत् शब्दः ज्ञातः। भूभृत् सदृशम् अस्य रूपाणि कर्तव्यानि, प्रत्याहारस्य रूपाणि कर्तव्यानि। अस्तु, अधुना अस्मिन्नेव सूत्रे इकः इति पदं षष्ठ्यन्तपदं वर्तते। इकः, भूभृतः, इकः, षष्ठीविभक्ति एकवचनं। यण् इति पदं प्रथमान्तं वर्तते। तथा अचि इति पदं सप्तम्यन्तं वर्तते। भूभृति इति सप्तमी, अचि इति सप्तमी। अस्तु, इकः इति षष्ठी, यण् इति प्रथमान्तम्, अचि इति सप्तम्यन्तम्। अधुना सूत्रार्थम् अग्रे अग्रे यथा यथा सूत्रे प्रथमान्तं किमपि पदम् आयाति चेत् अवगन्तव्यं सः ऐदर् आदेशः वर्तते और आगम इत्यादिकं। So whatever Panini ji puts in prathama vibhakti, either that will be adesha or agama. Okay. So and where to do this adesha and agama etc. So he will be providing shashti vibhakti or panchami vibhakti. First here let's understand shashti vibhakti. So within sutra or sutrartha they will provide some pada, shashthyanta pada. That shashthyanta pada will be sthani, where adesha and agama etc. is going to happen. Sthanam, sthani, you know, there will be some adesha and agama laterally. So whatever adesha agama is going to happen, that will be in prathama vibhakti, and where they are going to happen, that will be in shashthyanta vibhakti. Is that clear? Okay. Now to happen this adesha agama etc., there should be some nimitta, some cause. That always will be in seventh case. So seventh case shows nimitta. Prathama vibhakti says that this is the agama, this is the adesha, and shashti vibhakti shows here you have to do adesha etc. So now what is going to happen? Ikaha is shashtyanta. That means that is sthani. Adesha is going to happen on ika. What is that adesha? Prathamanta asti yan. Yan will be the adesha. And what is the nimitta? Nimitta achi. Is that clear? Up to this is clear? Right? Okay. Now, simple sutrartha is ikaha yan syat.
इ उ ऋ लृ एतेषां स्थाने य व र ल इति स्यात्। कदा? स्वरः परे सति, स्वरे परे सति अथवा अचि परे सति। एवमेव अर्थः। अस्यैव अर्थस्य विवरणं वरदराजाचार्येण क्रियते। सः वदति इकः स्थाने यन् स्यात् अचि संहितायां विषये। अचि परे सति यदि संहिता अपेक्षिता चेत् इकः स्थाने यन् स्यात्। अधुना वस्तुतः सूत्रे पदत्रयमेव इक् यण् अचि, इकः यण् अचि इति पदत्रयम्। एतानि सर्वाणि पदानि स्थाने स्यात् संहितायां विषये। एतानि पदानि कुतः आनीतानि इति प्रश्नः मनसि आयाति चेत् तस्य उत्तरं किम्? सूत्रेषु अदृष्टपदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। अस्माभिः सा पङ्क्ति दृष्टा आसीत् हलन्त्यम् इत्यस्मिन् सूत्रे। सूत्रेषु यद्यद् अदृष्टं पदं वर्तते तत् सूत्रान्तरात् अनुवर्तनीयम्। अस्तु, अत्र स्थाने इति शब्दः आगतः। स्थाने, केषां स्थाने? इकः स्थाने। अधुना तत्र एकं सूत्रम् अष्टाध्याय्यां वर्तते, षष्ठीस्थाने योगात्। तथा तेन किं भवति? स्थानेः निर्देशः भवति। इदं पदं स्थानिवाचकम्, अत्र आदेशादिकं कर्तव्यम् इति तस्य अर्थः। अस्तु, अधुना संहिता इति पदम् आगतं। संहिता इत्युक्ते किम्? सूत्रं दृष्टम् अस्माभिः। संहिता संज्ञा सूत्रं दृष्टं खलु? संज्ञा प्रत्यय किमासीत् तत् सूत्रं? परसन्निकर्षः संहिता। परसन्निकर्षः संहिता इति सूत्रं। नाम किं? वर्णानाम् अतिशयसन्निधिः संहिता। अत्रैव दर्शयामि पुनः तत् सूत्रं। परसन्निकर्षः संहिता, वर्णानाम् अतिशयः सन्निधिः सामीप्यं संहिता संज्ञया ज्ञायते। संहिता संज्ञम् अथवा संहिता संज्ञः स्यात् इति संहिता। अस्तु, संहितायां विषये यदा यदा संहिता अपेक्षिता अथवा संहितायाः विषयः अस्ति, संहितायाः विषये किं भवति? इकः स्थाने यन् स्यात्। उदाहरणं किम् अस्य कृते उच्यते? सुधि प्लस उपास्य इति स्थितिः। अधुना एतत् त्यजामि, किञ्चित् लिखित्वा प्रदर्शयामि, तेन अधिकं स्पष्टता तत्र भविष्यति। अत्र सुधि प्लस उपास्य उदाहरणमस्ति सुधि उपास्य। सूत्रे किं किम् उक्तम्? इकः स्थाने यन् स्यात्। कदा? अचि इति उक्तम्। अधुना यदि अस्य पदस्य सु उ ध इ उ पा स्य इदं यदि पश्यामः, अत्र प्रश्नः अस्ति मम। वस्तुतः इक् इत्यत्र दीर्घ इकारः तु न गृहीतः। इ उ ऋ लृ इत्येव उच्यते चेत् दीर्घ इकारस्य अत्र यदि तत्र आवश्यकता वर्तते चेत् तस्य ग्रहणं केन सूत्रेण कर्तव्यं? सवर्णीयानां ग्रहणं कर्तव्यं चेत् केन सूत्रेण कर्तव्यं? अनुदित सवर्णस्य च प्रत्ययः। अनुदित सवर्णस्य च प्रत्ययः इति सूत्रेण किम् उच्यते? पुनः तदपि लिखित्वा दर्शयामि। इको यण् अचि। अस्मिन् सूत्रे यण्
इति आदेशरूपेण विहितः अस्ति। सः प्रत्ययः नाम प्रतीयते विधीयते इति कृत्वा सः प्रत्ययः अस्ति। अप्रत्ययः कः इति चेत् इकः अपि अप्रत्ययः, अच् अपि अप्रत्ययः। अप्रत्ययः यदा यण्स्थः अण्स्थः यः अप्रत्ययः वर्तते तस्य कथनेन तेषां सर्वेषां प्रकाराणां ग्रहणं कर्तव्यम् इति सूत्रस्य अर्थः। अनुदितसवर्णस्य चाप्रत्ययः अप्रत्ययस्य अण् सर्वेषां वर्णानां सवर्णी भवति इति तस्य अर्थः। चेत् ह्रस्व इ इति कथनेन सर्वेपि 18 भेदाः स्वीकर्तुं शक्नुमः। लौकिकव्याकरणे तु साक्षात् ह्रस्वः इकारः दीर्घ इकारः तथा एव आवश्यकता भवति। अन्येषां प्रकाराणां तथा आवश्यकता न भवति, तेषाम् आवश्यकता वेदे भवति। अस्तु, तेन सूत्रेण किं स्वीकृतः? दीर्घ इकारः स्वीकृतः। अस्तु, पुनः इकोयनचि सूत्रं प्रति आगच्छामः। इकोयनचि सूत्रं किं वदति? इकः स्थाने यन् स्यात्, अचि नाम अच् परे सति इकः स्थाने यण् स्यात् इत्येव अर्थः। अधुना यदि पश्यामः, सामान्य जिज्ञासा मनसि आयाति यत् सु इत्यत्र विद्यमानः यः उकारः सः अपि इक् मध्ये आगच्छति। इ उ ऋ लृ उकारः अपि इक् मध्ये तु अस्ति एव खलु। अस्तु, एतत् कृत्वा एतत् रेड् करोमि। ततः अनन्तरम् इ इति अच् मध्ये आगच्छति। अच् नाम सर्वेपि स्वराः इति कथनेन अत्रापि यण् आदेशः क्रियते वा? तत्रापि प्राप्तः खलु। इको यनचि इति कथनेन सुधि इत्यत्र विद्यमानः यः सकार उत्तर उकारः अस्ति सः इक् मध्ये अस्ति एव, तथा अच् अपि परे वर्तते इति कृत्वा अत्रापि किं प्राप्तं? यण् प्राप्तं चेत् अनियमः अभूत्। अनियमः भवति इति कृत्वा तत्र एकम् अधुना नियमसूत्रं परिभाषासूत्रम् आगच्छति। परिभाषा किं, तस्य कार्यं किं भवति? यत्र यत्र अनियमः भवति तस्य नियमकरणार्थं यत् सूत्रं वर्तते तस्य नाम परिभाषासूत्रम्। अव्यवस्थां व्यवस्था आपादकं सूत्रं परिभाषासूत्रम् इति तस्य अर्थः अवगन्तव्यः। अधुना पुनः लघुं प्रति गच्छामः। प्रश्नः स्पष्टः अस्ति खलु? मम प्रश्नः अवगतः? सर थोड़ा सा हिंदी में ट्रांसलेट करेंगे, थोड़ा संस्कृत हमें टफ। अच्छा, कोई बात नहीं। सुधि और उपास्य ये दो पद हैं। अभी उन्होंने सूत्र में क्या कहा? इक के स्थान पर यन आदेश हो जाए जब अच परे हो, तो स्वर परे होने पर इक इस स्थान पे यन आदेश, ए उरु इनके स्थान पर यवरल आदेश हो जाए, इतना ही बताया उन्होंने। अभी क्या होगा? हमारा उदाहरण है सुधि उपास्य। इसमें सकार के उत्तर जो उकार है ना, वो जो ऊ है वो तो एक में आ जाता है, और ई इसमें जो सुधि इत्यत्र ई जो है वो अच में आ जाता है। तो यहाँ जो ऊ है ना, वहाँ भी यण प्राप्त हो गया है ना। सूत्र का अर्थ तो यहाँ भी लगने लग गया, लेकिन हमें तो करना है ई के स्थान पे, तो ये अनियम होने लगा। हमने सूत्र किया इक के स्थान पर, मतलब यहाँ करना है, तो ये तो जा रहा है सु के सुकार उत्तर जो उकार है वहाँ लक्षण जा रहा है, वहाँ भी यण प्राप्त होने लगा, तो ये अनियम हो गया। तो अभी उस नियम को सुधारने के लिए परिभाषा सूत्र आया अगला वाला, तस्मिन्निति निर्दिष्टे पूर्वस्य। उच्चताम, हमें यहाँ लिख सकते हैं परिभाषा सूत्रम तस्मिन् नीति निर्दिष्ट। तस्मिन्निति निर्दिष्टे
पूर्वस्य इति परिभाषासूत्रं। परिभाषासूत्रम् अधुना किं करिष्यति? तत्र नियमं करिष्यति, नियमनं करिष्यति। अस्तु, उच्यते तस्य अर्थः कः? सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अविवहितस्य पूर्वस्य बोध्यम्। अधुना इको यनचि इत्यत्र सप्तम्यन्तं पदं किम् आसीत्? अच्छ अचि इति सप्तम्यन्तं पदम्। अधुना उच्यते सप्तमी निर्देशेन विधीयमानं कार्यं किम् आसीत्? विधीयमानः कः आदेशः? स्थानं न, यण्। आदेशः कः आसीत्? यण्। यण् इति आदेशः। यदा यदा सप्तमी पदेन नाम अचि इत्यादिकं यदा उच्यते तदा यत् कार्यं कर्तव्यं भवति आदेशादि रूपेण, तत् कुत्र कर्तव्यम् उच्यते? वर्णस्य वर्णान्तरेण अव्यवहितस्य पूर्वस्य एव बोध्यम् इति। अवगतम्? अधुना पुनः लिखित्वा प्रदर्शयामि। एतत् भवतां सकाशे एतस्य कृते पुस्तकम् आवश्यकं। पुनः पुनः अत्र गच्छामि चेत् लिखित्वा न दर्शयामि। यदा लिखामि तदा पुस्तकं समीपे न भवति। अस्तु, अत्र पुनः आगच्छामि। अस्माकम् उदाहरणम् अस्ति सुधि प्लस् उपास्य। सुधि इत्यत्र उपास्य इत्यत्र अच् वर्तते। यत् अच् निमित्तीकृत्य आदेशः विधीयते यण्। यण् आदेशः भवति कदा? अचि परे सति। एवम् उच्यते। कुत्र भवेत् इति चेत् इकः स्थाने। अधुना सप्तमी इत्यनेन निर्दिष्टः यः आसीत् सः आसीत् उ। इ इति अपि अच् मध्ये आयाति, किन्तु प्रथमे एव सूत्रे संहिता इति पदं तैः स्थापितं। संहिता इति कथनेन धकार मध्ये व्यवधानेन आगतः इति कृत्वा सु इत्यत्र विद्यमानः उ तत्र आदेशः न भविष्यति। कस्मात्? तत्र व्यवधानमस्ति धकारस्य इति कृत्वा तत्र यद्यपि इकारः अच् मध्ये आयाति तर्हि अपि मध्ये व्यवधानं भवति इति कृत्वा सः अच् न स्वीकर्तव्यः इति कृत्वा साक्षात् अत्र आगच्छामः। अधुना स्थितिः अस्ति सुधि प्लस् उपास्य। उ इति अच् मध्ये आयाति, तं निमित्तीकृत्य धकार उत्तरे यः इकारः तस्य स्थाने आदेशः कर्तव्यः। कः आदेशः कर्तव्यः चेत् उच्यते यण् आदेशः कर्तव्यः। यण् आदेशः कर्तव्यः। अस्तु, एतावता क्लियर् अस्ति नास्ति उच्यताम्? आम्। न, यदि अस्ति चेदेव वक्तव्यं। अथवा मराठी भाषा हिंदी भाषायां वदिष्यामि अहं। पुनः एक बार बोलता हूँ। सर आप जी ठीक है, आप संस्कृत में बोलने के बाद थोड़ा सा हिंदी में ट्रांसलेट भी कर दीजिए, क्योंकि वहां पे थोड़ा हमको टफ जाता है। जी। तो पहले सूत्र का अर्थ ऐसा रहा, ई उ रुद्रु इनके स्थान पर य व र ल ये सारे आदेश होंगे। कब होंगे? अच परे होने पर। ऐसा साक्षात बोल देने से उ सकार उत्तर जो उ है यहाँ भी इक में आ जाता है, वो ध ये अच में आ जाता है। तो इस निमित्त को पकड़ करके मैं यहाँ आदेश कर सकता हूँ क्या? ऐसा प्रश्न होने पर वो बोलते हैं संहितायाम विषये। स्वरों के बीच में संहिता होनी चाहिए। संहिता कब नहीं होती? जब बीच बीच में कुछ व्यवधान आ जाता है तो उन दोनों की संहिता नहीं कहा जाएगा, उन दोनों को संहितायाम विषय नहीं कहा जाएगा। तो उकार और इकार के बीच में धकार आ जाने पर वो दोनों के लिए संहिता नहीं है।
लेकिन हमें तो संहिता का विषय ही चाहिए, मतलब दो स्वर परस्पर सामीप्य में आने चाहिए। यहाँ परस्पर सामीप्य में है ही नहीं दो स्वर, वहाँ धकार बीच में व्यवधान कर रहा है कि नहीं? तो क्या करना चाहिए, जहाँ जहाँ संहिता का विषय है वहाँ वहाँ आदेश करना चाहिए। तो धकार उत्तर जो ई है वो एक है स्थानीय रूप से, और उपास्य इत्यत्र यह उ वो भी अच में आ जाता है। तो हमें आदेश कहाँ करना चाहिए, यहाँ करना चाहिए। ठीक है, इतने तक आप क्लियर होना चाहिए। तस्मिन् इति निर्दिष्टे अपूर्वस्य इति सूत्रं किं करोति, सप्तम्यंत पदेन निर्दिष्टेन यत् कार्यं वर्तते, सप्तमी से विधीयमान जो कार्य कहा जाएगा वो कार्य पूर्वस्य बोध्यम, उसके पहले वाला जो वर्ण है ना वही होगा इति तस्य अर्थः। ठीक है, अभी फिर से मैं थोड़ा घुमा करके बताता हूँ। सुधी इसमें ई है, उपास्य इसमें ऊ है। ठीक है, ऐसा कहने पे ऊ इसके स्थान पर भी यण आदेश प्राप्त हो सकता है। कब, अच को निमित्त मान करके। अभी पूर्व वाले ई को निमित्त मान करके मैं आगे वाले ऊ के स्थान पर यदि यण आदेश करना चाहता हूं तो कर सकता हूं क्या, ऐसा प्रश्न आ सकता है। यदि मैं इस ई को जो अच में है, जो अच में आ जाता है, उसको निमित्त मान करके मैं इस ऊ के स्थान पे यण आदेश कर सकता हूं क्या, ऐसा प्रश्न आता है। तो बोलते हैं नहीं, सप्तमी तस्मिन् इति निर्दिष्टे पूर्वस्य कार्यं बोध्यम, हाँ पूर्वस्य एव बोध्यम। तो जब जब अच कहा निमित्त करके आएगा ना, वो जब निमित्त रहेगा तो जो भी आदेशादि कार्य करना है वो पूर्व वाले में ही करना है, ऐसा नियम तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन ने कर दिया। अभी इतने तक शायद क्लियर हो, नहीं होगा तो और हर एक सूत्र में मैं स्पष्ट करता जाऊंगा। ठीक है, अभी अगला वाला सूत्र, यदि आप सबके पास किताब है तो अच्छा रहेगा। ठीक है, अभी क्या हुआ, इको यनचि इत्यनेन सूत्रेण यनादेशः विधीयते, सः कुत्र कर्तव्यः इति चेत् तस्मिन् इति निर्दिष्ट पूर्वस्य ही कर्तव्यम् इत्यनेन धि इत्यत्र यः ई तत्र आदेशादिकं कर्तव्यम्। अस्तु, सुधि प्लस उपासि इत्यत्र इकारस्य स्थाने यण् इति आदेशः, किन्तु स्थानीय रूपेण विद्यमानः ई एकः एव अस्ति। यण् इति कथनेन चत्वारः वर्णाः तत्र आगताः, य व र ल। अस्तु, एक एव स्थाने चत्वारः वर्णाः इति कृत्वा तत्र एकस्मिन् यदि स्थाने एकं यदि पदम् आवश्यकं, यद् एकम् एव पदम् अस्ति, तत्र चत्वारः जनाः न उपवेष्टुं शक्नुवन्ति इति चेत् तत्र का स्थितिः, तस्य समाधानं कथं कर्तव्यम् इति चेत् अग्रिमं सूत्रमस्ति, उच्यतां स्थानेन्तरतमः। हाँ, स्थानेन्तरतमः, स्थाने अंतरतमः आदेशः भवेत्। तस्य अर्थः प्रसंगे सति सदृशतमः आदेशः स्यात्। अनेन सूत्रेण किं भविष्यति, यः यः स्थानी वर्तते, अत्र इकारः स्थानी वर्तते, सुधि इत्यत्र इकारः स्थानी रूपेण अस्ति, तस्य स्थानेन्तरतमः, तस्य स्थानेः सदृशः आदेशः आनेतव्य। य र ल व इत्यत्र सदृशः समानः आदेशः कः, तद्भवद्भिः अन्वेष्टव्यः। यकारः अस्ति उत रकारः अस्ति, वकारः अस्ति उत लकारः अस्ति, कः अस्ति? अस्तु, स्थानं यस्य समानं सः परस्पर सवर्णी,
तुल्यास्य प्रयत्नं सवर्णम सवर्णम यस्य स्थानं समानं सः सवर्णी यस्य आभ्यंतर प्रयत्नः समानः सः अपि सवर्णी सर्वेपि स्वरा सर्वेषां स्वराणाम् आभ्यंतर प्रयत्न विवृत्त प्रयत्न एव किन्तु अधुना स्थानविषये द्रष्टव्यम् इकारस्य स्थानं किम् इचुयशानां तालु इकारस्य स्थानं तालु वर्तते यवरल इत्यत्र केवल यकारस्य स्थानमस्ति य इति कृत्वा तत्र यकार एव आनेतव्य इति अनेन सूत्रेण विधीयते यत्र यत्र अतिशय सदृशतमता वर्तते सादृश्यं वर्तते सः आदेशरूपेण आनेतव्यः इति अर्थः अस्तु इत्यनेन किम् अभूत् सु ध इकारः आसीत् इकारस्य स्थाने यकारः आगच्छति चेत् सुधै उपास्य इति अभूत् इति जाते सति किं कर्तव्यम् अग्रिमं सूत्रम् अनचि च अनचि च इति सूत्रं तस्य अर्थः कः अचः परस्य यरः द्वे वास्तः न तु अचि सूत्रस्य सरलः अर्थः एवम् अचः परस्य अचः नाम स्वरः पुरतः यः यर् वर्तते अधुना अत्र पश्यन्तु सु इत्यत्र स्वरः वर्तते तत्र परः कः धकारः अस्ति सः धकारः यर् मध्ये आगच्छति वा आगच्छति यवरट् लण् यमङ्गणनं जभै घड धस् धकारः अस्ति तस्य किं कर्तव्यं द्वित्वं कर्तव्यं कदा कर्तव्यं तस्य पुरतः अच् न स्यात् अत्र तु यकारः अस्ति यकार अच् मध्ये न आयाति अभी इस सूत्र से क्या क्या होगा अनचीच इस सूत्र से स्वर के आगे यदि यर प्रत्याहारस्थ कोई वर्ण आता है जैसे कि ध यर प्रत्याहार में आ जाता है उसके पहले स्वर भी है उसके बाद स्वर नहीं होना चाहिए यदि ऐसी स्थिति है तो उसको द्वित्व हो जाता है अभी उससे क्या हो गया सु ध थ य इतना हो गया ठीक है इतने तक समझ में आया अभी वो जो पूर्व धकार है ना उसको दकार हो अन्य म्यूट कुर्वन्तु धकार हो जाता है उसके लिए सूत्र में है झलाम जश झसी झलाम जश झसी इति सूत्रम जश झसी इति तस्य तु सरलः झलाम इति षष्ठ्यन्तं रूपं स्थानीयरूपेण अस्ति जश इति आदेशं निमित्तं किम् अस्ति इति चेत् झषि झभगडधश् झभगडध तथा जबगडद इति निमित्तं कस्यां स्थाने झलां स्थाने आदेशरूपेण जश् नाम वर्गस्य तृतीयाक्षरं भविष्यति अत्र धकारः आसीत् सः झल् मध्ये आगच्छति अपरः धकारः स जश् मध्ये आगच्छति इति कृत्वा पूर्वधकारस्य स्थाने जश् नाम वर्गस्य तृतीयाक्षरं भविष्यति त थ द इति तृतीयाक्षरं तस्य अधुना दकारस्य तत्र आदेशरूपेण विधानं कृतं चेत्तेन किं जातं सु द ध य अधुना तत्र किं वर्तते सु द ध य अधुना तत्र संयोगः वर्तते संयोग इत्यस्य व्याख्या स्मर्यते वा हलोऽनन्तरा संयोगः इति सेकेंड लास्ट सूत्रम हलोऽनन्तरा संयोगः नाम किं यत्र व्यञ्जना साक्षात् परस्परं सन्निकर्षेते वर्तन्ते व्यञ्जनानि तदा तेषां संयोगः संज्ञा
चेत् अत्र संयोगः अस्ति दकारः धकारः यकारः तस्य अन्ते यद्विद्यमानं पदं वर्तते विद्यमानं संयोगान्तं यत् पदं तद् अन्त्यस्य लोपः स्यात्। ठीक है। अधुना अत्र सुधधय इत्यत्र संयोगः अस्ति इति कृत्वा तत् पदं संयोगान्तं पदम् अभूत्। संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्। अधुना इति कथनेन अन्त्यस्य पदस्य एव लोपः प्राप्तः। सुदधय इत्यस्य सम्पूर्णस्य पदस्य लोपः प्राप्तः। तद्वारणार्थं तत्तु अनिष्टं, सुधि तु आवश्यकं, किन्तु सर्वस्य सुदधय इति पदस्य लोपः प्राप्तः। तत्प्राप्ते सति नियमकारणार्थं पुनः एका परिभाषा आयाति, अलोन्त्यस्य इति परिभाषा। तस्य अर्थः कः? षष्ठे निर्दिष्टः अन्त्यस्य अल् आदेशः स्यात्, अलः आदेशः स्यात्। उच्यते आदेशादि। अधुना लोपः इति आदेशः उक्तः, सः कुत्र कर्तव्यः इति चेत् षष्ठे निर्दिष्टः अन्त्य यः अल् वर्तते तस्य अलः स्यात् आदेश। सुधधय इत्यत्र अन्त्य कः आसीत्? य। तस्य स्थाने लोप इति आदेशः कर्तव्यः। नाम किं? यकारस्य लोपः प्राप्तः। किन्तु यदि यकारस्य लोपः क्रियते चेत् साधुरूपं न लभ्यते इति कृत्वा वार्तिककाराः तत्र आयान्ति। ते वदन्ति यणः प्रतिषेधो वाच्यः। नाम किं? यकारस्य लोपः न कर्तव्यः इति तस्य अर्थः। यदि यकारस्य लोपः न क्रियते चेत् रूपं कथं? शुद्ध्युपास्य इति। एतावता अस्माभिः यणसन्धेः प्रथमम् उदाहरणं समाप्तम्। अत्र बहवः सन्देहाः तत्र भवतां मनसि स्युः। तेषां विषये अधिकं चिन्तनं श्वः तु अग्रिमे सप्ताहे तु करिष्यामः, किन्तु अग्रिमात् सप्ताहात् प्राक् भवद्भिः सम्यक्तया अयं विषयः अवगन्तव्यः। यदि तादृशी आवश्यकता अस्ति चेत् पुनः कक्षां स्वीकुर्मः, विस्तारेण अस्य विषये पश्यामः। अद्य सर्वेषां सूत्राणां सूक्ष्मतया अध्ययनं कुर्वन्तु। सप्तसूत्राणि अस्माभिः दृष्टानि। तेषां यद्यत् अभिप्रायः सः अभिप्रायः भवद्भिः अवगन्तव्यः। अस्तु। चेत् सप्तसूत्राणि अधिकानि आसन्, क्षम्यतां, किन्तु विषयः समापनीयः आसीत्। शुद्ध्युपास्य इति रूपं तु तत्साधनार्थं तु